बलवांश्चोपशान्तश्च पुराणः पुण्यचञ्चुरी कुरु कर्ता कुरु वासी कुरु भूतो गुणौषधः बलवांश्चोपशान्तश्च पुराणः पुण्यचञ्चुरी कुरु कर्ता कुरु वासी कुरु भूतो गुणौषधः बलवांश् चोपशान्तश्च पुराणः पुण्यचञ्चुरी कुरु कर्ता कुरु वासी कुरु भूतो गुणौषधः बलवांश्चोपशान्तश्च पुराणः पुण्यचञ्चुरी कुरु कर्ता कुरु वासी कुरु भूतो गुणौषधः सर्वाशयो दर्भचारी सर्वेषां प्राणिनां पतिः देवदेवः सुखासक्तः सदसत् सर्वरत्नवित्. The word here is sadasat, sad, asad, सर्वरत्नवित्. सर्वाशयो दर्भचारी सर्वेषां प्राणिनां पतिः सर्वाशयो दर्भचारी सर्वेषां प्राणिनां पतिः देवदेवः सुखासक्तः सदसत् सर्वरत्नवित्. सर्वाशयो दर्भचारी सर्वेषां प्राणिनां पतिः देवदेवः सुखासक्तः सदसत् सर्वरत्नवित्. कैलासगिरिवासी च हिमवद् गिरिसंश्रयः कूलहारी कूलकर्ता बहुविद्यो बहुप्रदः कैलासगिरिवासी च हिमवद् गिरिसंश्रयः कूलहारी कूलकर्ता बहुविद्यो बहुप्रदः कैलासगिरिवासी च हिमवद्गिरिसंश्रयः कूलहारी कूलकर्ता बहुविद्यो बहुप्रदः कैलासगिरिवासी च हिमवद्गिरिसंश्रयः कूलहारी कूलकर्ता बहुविद्यो बहुप्रदः वणिजो वर्धकी वृक्षो बकुलश्चन्दनश्छदः सारग्रीवो महाजतृरलोलश्च महौषधः. Word there is bakulash chandanash chadaha. बकुलश चंदनश छदः बकुलश चंदनश छदः महाजतृ रलोलश्च महाजतृ रलोलश्च महाजतृ रलोलश्च वणिजो वर्धकी वृक्षो बकुलश्चन्दनश्छदः सारग्रीवो महाजतृरलोलश्च महौषधः वणिजो वर्धकी वृक्षो बकुलश्चन्दनश्छदः सारग्रीवो महाजतृरलोलश्च महौषधः सिद्धार्थकारी सिद्धार्थश्छन्दो व्याकरणोत्तरः सिंहनादः सिंहदंष्ट्रः सिंहगः सिंहवाहनः
सिद्धार्थकारी सिद्धार्थश छंदो व्याकरणोत्तरः सिंहनादः सिंहदंष्ट्रस् सिंहगस् सिंहवाहनः सिद्धार्थकारी सिद्धार्थश छंदो व्याकरणोत्तरः सिद्धार्थकारी सिद्धार्थश छंदो व्याकरणोत्तरः सिद्धार्थकारी सिद्धार्थश्छन्दो व्याकरणोत्तरः सिंहनादः सिंहदंष्ट्रस् सिंहगः सिंहवाहनः सिद्धार्थकारी सिद्धार्थश्छन्दो व्याकरणोत्तरः सिंहनादः सिंहदंष्ट्रः सिंहगः सिंहवाहनः प्रभावात्मा जगत्कालस्थालो लोकहितस्तरुः सारंगो नवचक्रांगस् क्षम्यताम् सारंगो नवचक्रांगः केतुमाली सभावनः प्रभावात्मा जगत्कालस्थालो लोकहितस्तरुः सारंगो नवचक्रांगः केतुमाली सभावनः प्रभावात्मा जगत्कालस्थालो लोकहितस्तरुः सारंगो नवचक्रांगः केतुमाली सभावनः प्रभावात्मा जगत्कालस्थालो लोकहितस्तरुः सारंगो नवचक्रांगः केतुमाली सभावनः भूतालयो भूतपति रहो रात्र मनिंदितः Oh, I think I missed one line. Pardon me. No, it's the same. भूतालयो भूतपतिर् अहोरात्र मनिंदितः. Here you split it as bhuta patir aho ratram aninditah. That's the technical way to split the sandhis. However, what you will do is you will say it as bhuta pati raho ratra maninditah. भूतालयो भूतपतिर् अहोरात्रमनिन्दितः भूतालयो भूतपतिरहोरात्रमनिन्दितः भूतालयो भूतपतिरहोरात्रमनिन्दितः वाहिता सर्वभूतानां निलयश्च विभुर्भवः अमोघः संयतो ह्यश्वो भोजनः प्राणधारणः वाहिता सर्वभूतानां निलयश्च विभुर्भवः अमोघः संयतो ह्यश्वो भोजनः प्राणधारणः वाहिता सर्वभूतानां निलयश्च विभुर्भवः अमोघः संयतो ह्यश्वो भोजनः प्राणधारणः
वाहिता सर्वभूतानां निलयश्च विभुर्भवः अमोघः संयतो ह्यश्वो भोजनः प्राणधारणः धृतिमान् मतिमान् दक्षः सत्कृतश्च युगाधिपः गोपालिर्गोपतिर्ग्रामो गोचर्म वसनो हरिः. So make it as धृतिमान मतिमान दक्षस सत्कृतश्च युगाधिपः. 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 Here it is गोपालिर गोपतिर ग्रामो गो चर्म वसनो हरिः. गोपालिर गोपतिर ग्रामो गो चर्म वसनो हरिः. गोपालिर गोपतिर ग्रामो गोचर्म वसनो हरिः. गोपालिर गोपतिर ग्रामो गोचर्म वसनो हरिः. धृतिमान मतिमान दक्षस सत्कृतश्च युगाधिपः. गोपालिर्गोपतिर्ग्रामो गोचर्म वसनो हरिः. हिरण्यबाहुश्च तथा गुहापालः प्रवेशिनां प्रकृष्टारिर्महाहर्षो जितकामो जितेन्द्रियः. हिरण्यबाहुश्च तथा गुहापालः प्रवेशिनां प्रकृष्टारिर्महाहर्षो जितकामो जितेन्द्रियः. Here you split it as प्रकृष्टारिर महाहर्षो जितकामो जितेन्द्रियः. हिरण्यबाहुश्च तथा गुहापालः प्रवेशिनां प्रकृष्टारिर्महाहर्षो जितकामो जितेन्द्रियः. हिरण्यबाहुश्च तथा गुहापालः प्रवेशिनां प्रकृष्टारिर्महाहर्षो जितकामो जितेन्द्रियः. गान्धारश्च सुवासश्च तपःसक्तो रतिर्नरः. महागीतो महानृत्यो ह्यप्सरो गणसेवितः. ह्यप्सरो गणसेवितः. He apsaro becomes hyapsaro. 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 गान्धारश्च सुवासश्च तपःसक्तो रतिर्नरः. महागीतो महानृत्यो ह्यप्सरो गणसेवितः. गान्धारश्च सुवासश्च तपःसक्तो रतिर्नरः.
महागीतो महानृत्यो ह्यप्सरो गणसेवितः महाकेतुर्महाधातुर्नैकसानुचरश्चलः आवेदनीय आदेशः सर्वगन्धसुखावहः. Listen carefully. Mahaketur, Mahadhatur, Naika Sanu Charash Chalaha Avedaniya Adeshaha Sarva Gandha Sukha Vahaha Sarva Gandha Sukha Vahaha Sarva Gandha Sukha Vahaha महाकेतुर महाधातुर नैकसानु चरश्चलः आवेदनीय आदेश सर्वगंध सुखावहः महाकेतुर महाधातुर नैकसानुचरश्चलः आवेदनीय आदेश सर्वगंध सुखावहः महाकेतुर महाधातुर नैकसानुचरश्चलः आवेदनीय आदेश सर्वगंध सुखावहः तोरणस्तारणो वातः परिधीपतिखेचरः संयोगो वर्धनो वृद्धो अतिवृद्धो गुणाधिकः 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 नित्य आत्मसहायश्च देवासुरपतिः पतिः युक्तश्च युक्तबाहुश्च देवो दिवि सुपर्वणः नित्य आत्मसहायश्च देवासुरपतिः पतिः युक्तश्च युक्तबाहुश्च देवो दिवि सुपर्वणः नित्य आत्मसहायश्च देवासुरपतिः पतिः युक्तश्च युक्तबाहुश्च देवो दिवि सुपर्वणः आषाढश्च सुषाण्ढश्च ध्रुवोऽथ हरिणो हरः वपुरा वर्तमानेभ्यो वसुश्रेष्ठो महापथः आषाढश्च सुषाण्ढश्च ध्रुवोऽथ हरिणो हरः वपुरावर्तमानेभ्यो वसुश्रेष्ठो महापथः आषाढश्च सुषाण्ढश्च ध्रुवोऽथ हरिणो हरः वपुरा वर्तमानेभ्यो वसुश्रेष्ठो महापथः आषाढश्च सुषाण्ढश्च ध्रुवोऽथ हरिणो हरः वपुरा
वर्तमानेभ्यो वसुश्रेष्ठो महापथः शिरोहारी विमर्शश्च सर्वलक्षणलक्षितः अक्षश्च रथयोगी च सर्वयोगी महाबलः शिरोहारी विमर्शश्च सर्वलक्षणलक्षितः अक्षश्च रथयोगी च सर्वयोगी महाबलः शिरोहारी विमर्शश्च सर्वलक्षणलक्षितः अक्षश्च रथयोगी च सर्वयोगी महाबलः. Pay attention. Samamnayo samamnayas तीर्थदेवो महारथः निर्जीवो जीवनो मन्त्रशुभाक्षो बहुकर्कशः समाम्नायो समाम्नायस्तीर्थदेवो महारथः निर्जीवो जीवनो मन्त्रशुभाक्षो बहुकर्कशः समाम्नायो समाम्नायस्तीर्थदेवो महारथः निर्जीवो जीवनो मन्त्रशुभाक्षो बहुकर्कशः समाम्नायो समाम्नायस्तीर्थदेवो महारथः निर्जीवो जीवन क्षम्यताम् निर्जीवो जीवनो मन्त्रशुभाक्षो बहुकर्कशः समाम्नायो समाम्नायस्तीर्थदेवो महारथः निर्जीवो जीवनो मन्त्रशुभाक्षो बहुकर्कशः रत्नप्रभूतो रत्नांगो महार्णव निपानवित् मूलं विशालो ह्यमृतो व्यक्ता व्यक्तस्तपोनिधिः रत्नप्रभूतो रत्नांगो महार्णव निपानवित् महार्णव निपानवित् महार्णव निपानवित् मूलं विशालो ह्यमृतो व्यक्ता व्यक्तस्तपोनिधिः व्यक्ता व्यक्तस्तपोनिधिः व्यक्ता व्यक्तस्तपोनिधिः रत्नप्रभूतो रत्नांगो महार्णव निपानवित् मूलं विशालो ह्यमृतो व्यक्ता व्यक्तस्तपोनिधिः रत्नप्रभूतो रत्नांगो महार्णव निपानवित् मूलं विशालो ह्यमृतो व्यक्ता व्यक्तस्तपोनिधिः आरोहणो धिरोहश्च शीलधारी महायशाः सेनाकल्पो महाकल्पो योगो युगकरो हरिः आरोहणो धिरोहश्च
शीलधारी महायशाः सेनाकल्पो महाकल्पो योगो युगकरो हरिः आरोहणो धिरोहश्च शीलधारी महायशाः सेनाकल्पो महाकल्पो योगो युगकरो हरिः आरोहणो धिरोहश्च शीलधारी महायशाः सेनाकल्पो महाकल्पो योगो युगकरो हरिः. Now I would like all of you to one by one chant these verses. From where? From, I hope all of you have your books with you. Does anybody require scrolling? I think Indira Arya may require scrolling, but other than her, anybody else who doesn't have the book? Going to be in the listening mode only, please. Thank you. Sorry, would you like the scrolling? No, no. I'm going to be in the listening mode. Okay. Thank you. I would like Miss Bhavani, is she there? Mrs. Bhavani? Okay. Mrs. Pushpa? Pushpa ma'am, are you there? Yes, just a minute. I'm just engaged in something. Okay. I'll go next. Okay. Who else? Bhavani ma'am, you're there? Yeah, I there. I just I had not unmuted myself. I was talking. I just noticed that I hadn't unmuted. Okay. So I had joined about 10 minutes late. So if you don't mind, I will just look over the earlier verses covered while before I had joined, Okay. and then I'll start chanting. Okay. If somebody who has Okay. joined from the beginning. Sure. No worries. Meena ma'am, would you like to chant? Test lesson, sir. Will you like to chant from here? Balavamsho Pashantascha. From there till 120 till 125. I would like, since you have very nice pronunciation, I would like you to repeat every verse twice, please. In my book, the count differs, sir. Okay, so please start from Balavans Chopashantascha. Okay. बलवांशोपशान्तश्च पुराण पुण्य चञ्चुरी कुरुकर्ता कुरुवासी कुरुभूतो गुणौषधः
सुवासश्च तपश्शक्तो रतिर्नरः महागीतो महानित्यो रप्सरो गणसेवितः महागीतो महानित्यो रप्सरो गणसेवितः महाकेतुर्महाधातुर्नैकसानुश्चरश्चलः महाकेतुर्महाधातुर्नैकसानुश्चरश्चलः आवेदनीय आदेशः सर्वगन्धसुखावहः आवेदनीय आदेशः सर्वगन्धसुखावहः तोरणस्तारणो वातः परीखि पतिखेचरः तोरणस्तारणो वातः परिधि पतिखेचरः संयोगो वर्धनो वृद्धो अतिवृद्धो गुणाधिकः संयोगो वर्धनो वृद्धो अतिवृद्धो गुणाधिकः नित्य आत्मा सहायश्च देवासुरपतिः पतिः नित्य आत्मा सहायश्च देवासुरपतिः पतिः युक्तश्च युक्तबाहुश्च देवो दिवि सुपर्वणः युक्ताश्च युक्तबाहुश्च देवो दिवि सुपर्वणः आषाढश्च सुषाढश्च आषाढश्च सुषाढश्च ध्रुवोऽथ हरिणो हरः आषाढश्च सुषाढश्च आषाढश्च सुषाढश्च ध्रुवोऽथ हरिणो हरः वपुरावर्तमानेभ्यो वसुश्रेष्ठो महापथः वपुरावर्तमानेभ्यो वसुश्रेष्ठो महापथः शिरोहारी विमर्शश्च सर्वलक्षणलक्षितः शिरोहारी विमर्शश्च सर्वलक्षणलक्षितः अक्षरश्च योगी च सर्वयोगी महाबलः अक्षरश्च रथयोगी च सर्वयोगी महाबलः समाम्नायो समाम्नाय तीर्थदेवो महारथः समाम्नायो समाम्नाय तीर्थदेवो महारथः निर्जीवो जीवनो मन्त्रः शुभाक्षो बहुकर्कशः निर्जीवो जीवनो मन्त्रः शुभाक्षो बहुकर्कशः रत्नप्रभूतो रक्तांगो महार्णव निपानवित् रत्नभूतो रक्तांगो महार्णव निपानवित् मूलं विषाणु ह्यमृतो व्यक्ताव्यक्तस्तपोनिधिः मूलं विषाणु ह्यमृतो व्यक्ताव्यक्तस्तपोनिधिः आरोहणोऽधिरोहश्च शीलधारी महायशाः आरोहणोऽधिरोहश्च शीलधारी महायशाः That's all. सेनाकल्पो That's all. Okay. सेनाकल्पो महाकल्पो योगो युगकरो हरिः सेनाकल्पो महाकल्पो योगो युगकरो हरिः युगरूपो yes. महारूपो महानागहनो वधः युगरूपो महारूपो महानागहनो वधः That's it. Thank you so much. Very nice. Once again, great effort, great attempt, and it was very nice to hear. Who else would like to chant? Thank you. Savita Srinivasa, would you like to chant a few verses? Hari Om, sir. Hari Om. Yes. Can you chant from 120, 115 to 10 verses? This one. Okay, that is Ritiman Matiman Dakshaha. okay, sir.
कृतिमान् मतिमान् दक्षस्तकृतश्युगदाधिपः गोपालिर्गोपतिर्ग्रामो गोचर्मवसनो हरिः कृतिमान् मतिमान् दक्षः सत्कृतश्च युगाधिपः गोपालिर्गोपतिर्ग्रामो गोचर्मवसनो हरिः. One time is enough, ma'am. One time is enough because we are running short of time. हिरण्यबाहुश्च तथा गुहापालः प्रवेशिनां प्रकुष्टारिर्महाहर्षो जितकामो जितेन्द्रियः गान्धारश्च सुवासश्च तपसक्तोरतिर्नरः महागीतो महानृत्यो रप्सरो गणसेवितः महाकेतुर्महाधातुर्नैकसानुर्चरश्चलः अवेदनीय आदेशः सर्वगन्धा सुखावहः तोरणस्तारणो वातः परिधिपति खेचरः संयोगो वर्धनो वृद्धो अतिवृद्धो गुणाधिकः नित्य आत्मसहायश्च देवसुरपतिः पतिः युक्तश्च युक्तबाहुश्च देवो दिवि सुपर्वणः आषाढश्च सुषाढश्च ध्रुवोऽथ हरिणो वपुरमानेभ्यो वसुश्रेष्ठो महा शिरोहरि विमर्शश्च सर्वलक्षणलक्षितः अक्षश्च रत्वा योगी च सर्वयोगी महाबलः समां नायस्तीर्थदेवो महारथः निर्जीवो जीवनो मन्त्रः शुभाक्षो बहुकर्कशः रत्नप्रभूतो रत्नांगो महार्णवनिपानवित् मूलं विषादोऽमृतो व्यक्तस्तपोनिधिः आरोहणोऽधिरोहश्च शीलधारी महायशाः सेनाकल्पो महाकल्पो योगो युगकरो हरिः. This is once again very magnificent. Like always, a very nice emphasis on the pronunciation. Let's just continue with a few more verses and we shall stop. There seems to be some question in the chat. Yamini ma'am asks, since I joined recently, I would like to know if the split pronunciation for the entire Sahasranama is uploaded somewhere. This is very helpful for beginners like me. So yes, we have been discussing the Sahasranama from I think 15th. So all those, I think it's the 11th day. So all these 10 videos have already been recorded and uploaded on the YouTube channel called Samskrita Nandini, which I shall share the link of in the group once again. So you can always find any recording of these 15 days over there. Yeah, and I will also be sharing the recording. I would not say a recording. It was the musical rendition of the Shiva Sahasranama on the group once again. Yes, Indra ma'am. Hello, Indra ma'am, can you hear me? I'm sorry, I had not unmuted. Sorry. Yeah, in Vishnu Sahasranama we have two slokas, Vanamali
and Sri Rama Rama Rameti, they say sacred or holy shlokas, which when chanted, okay, is equivalent to the whole Sahasranama. Are there any shlokas like that when you Unfortunately, no. But in Shiva Sahasranama, at least to my knowledge, there is not. However, they say the king of all mantras is Om Namah Shivaya, and in one other place they say the Shiva's 1,000 names are actually just mappings of the 5 letters Namah Shivaya, uh, in its manifold form. So there is no single mantra, but yes, Om Namah Shivaya mantra itself is said to be very, very powerful, very potent also. In fact, all the sannyasis actually give that upadesha of Namah Shivaya or Om Namah Shivaya en masse, and that seems to be one of the most popular and most powerful mantras too. So that can be used as maybe the japa, let's say 108 japa of Om Namah Shivaya itself is sufficiently capturing all the punya which is present in the Shiva Sahasranama. Thank you. Just 2 more verses. Is there any other question? Yes, Kusu ma'am. Namaste. Yes, Yeah, namaste. namaste. In one of the shlokas, it says that he's wearing the gocharma, Hmm. that is the cows. Yes. Huh. Yeah. And I've also heard that he wears tiger skin, Correct. and also the blooded or bloody elephant skin. Correct. Yeah. So all 3 are true, and at different positions, he is known to wear different things. I mean, he is quite choosy in his fashion style. So he does wear he also wears the deer skin also sometimes. And Gocharma Vasanaha is true, it means the skin of the cattle, but it also could mean he lives in the Gocharma, because Gocharma is known to have very medical and strong proper, which is why it is used as leather as antibacterial properties. Vasana can mean either that he actually dresses himself with it, or it can also mean he lives in it. So that is one. Yes, so Krittivasas is that elephant skin that he wears. And in fact, one of the Namavalis also actually talked about that. And I think in the 20th, yeah. Don't say that he had any fights with Gaja or. Correct. He did kill the Gajasura. So there was this Asura wreaking havoc. And first, it was Ganapati who was made to go and fight him, but he returned unsuccessful. And then Subramanya went, and he also returned unsuccessful. And finally, it was Shiva himself who slayed the Gajasura, and thus he tore away the skin with his bare hands and clad himself with it, and so it became a very bloody, strained elephant skin. Correct. Yeah. Okay. Dhanyawad. Dhanyawad. And so let's continue. Any more questions? Okay. My idea is to complete at least till 1:30 today, but let's see how far we can go. And so that tomorrow we will complete 150, and then we will resume with the discussion of meanings on Monday and Tuesday, and that will mark the completion of the Shiva Sahasranama. Just come to the verse. युगरूपो महारूपो महानागहनो वधः न्यायनिर्वपणः पादः पंडितो ह्यचलोपमः युगरूपो महारूपो महानागहनो वधः
न्यायनिर्वपणः पादः पंडितो ह्यचलोपमः युगरूपो महारूपो महानागहनो वधः न्यायनिर्वपणः पादः पंडितो ह्यचलोपमः. This is ह्यचलोपमः. He achalopama becomes hyachalopamaha. Yugarupo maharupo mahanagahano vadhaha nyaya nirvapanah padah pandito hyachalopamaha bahumalo mahamalashashi harasulochanaha विस्तारो लवणः कूपः त्रियुगः सफलोदयः. कूपस् त्रियुगस्, कूपस् त्रियुगस्, कूपस् त्रियुगस्. बहुमालो महामालः शशि हरसुलोचनः विस्तारो लवणः कूपस् त्रियुगः सफलोदयः. बहुमालो महामालः शशि हरसुलोचनः विस्तारो लवणः कूपस् त्रियुगः सफलोदयः. त्रिलोचनो विषण्णाङ्गो मणिविद्धो जटाधरः बिन्दुर्विसर्गः सुमुखः शरः सर्वायुधः सहः. Each word has visarga. So the first visarga turns into sa, second into sha, third again into sa, and fourth is also sa. त्रिलोचनो विषण्णाङ्गो मणिविद्धो जटाधरः बिन्दुर्विसर्गः सुमुखः शरः सर्वायुधः सहः. त्रिलोचनो विषण्णाङ्गो मणिविद्धो जटाधरः बिन्दुर्विसर्गः सुमुखः शरः सर्वायुधः सहः. त्रिलोचनो विषण्णाङ्गो मणिविद्धो जटाधरः बिन्दुर्विसर्गः सुमुखः शरः सर्वायुधः सहः. निवेदनः सुखाजातः सुगन्धारो महाधनुः गन्धपाली च भगवान् नुत्थानः सर्वकर्मणां. निवेदनः सुखाजातः सुगन्धारो महाधनुः गन्धपाली च भगवान् नुत्थानः सर्वकर्मणां. निवेदनः सुखाजातः सुगन्धारो महाधनुः गन्धपाली च भगवान् नुत्थानः सर्वकर्मणां. मन्थानो बहुलो वायुः सकलः सर्वलोचनः तलस्तालः करस्थाली ऊर्ध्वसंहननो महान्. मन्थानो बहुलो वायुः सकलः सर्वलोचनः तलस्तालः करस्थाली ऊर्ध्वसंहननो महान्. मन्थानो बहुलो वायुः सकलः सर्वलोचनः तलस्थालः करस्थाली ऊर्ध्वसंहननो महान्. मन्थानो बहुलो वायुः सकलः सर्वलोचनः तलस्तालः करस्थाली ऊर्ध्वसंहननो महान्. All right, so these have been the 15 verses for today.
We started at from 115. Tomorrow we shall just try to finish the recitation at least of the 20 verses which are remaining. 150, I believe, is the number of verses. 153. So we shall do that tomorrow, and Monday we shall resume the discussion of meanings of all from 105. And so after the Sahasranama Stotram, at least by Shivaratri, we will have completed the Purva Pithika and the actual Stotram. Maybe after Shivaratri, we can discuss the Phalashruti. So let's wind it up for today. Meet you guys tomorrow. Namaste. There are more than 150 shlokas, no? Correct. 153 in this document, it says. And that is only till the actual Sahasranama. And after the Sahasranama, there is the Phalashruti also, which is some 30 more verses, 30 more shlokas. Yes. So, It is given about 32 shlokas. right. We'll discuss them also. We'll discuss those, but after Shivaratri. Okay, sir. Thank you. Okay. Dhanyavada. Namaste. Dhanyawada. Dhanyawada. Namaste. Namaste. Dhanyawada. Dhanyavada. Namaste. Namaste. Dhanyavada. ನಿಮ್ಮ ಊರು ಯಾವುದು? ನಮ್ದು ಇಲ್ಲೇ ಬೆಂಗಳೂರೇನೆ. ನಿಮ್ದು ಮೇಡಮ್? ಮೊದ್ಲಿಂದನೂ ಬೆಂಗಳೂರು?